न्यूज वार्ता प्रसारणे अथ वार्ताः विस्तरेण प्रधानमंत्री नरेंद्र मोदी अद्य कर्नाटकस्य चिक्का बल्लापुर स्थले श्री मधुसूदन साई आयुर्विज्ञान संधानुसंधान संस्थानम् उद्घाटयिष्यति। एतत् संस्थानम् मानव उत्कृष्टतायै श्री सत्य साई विश्वविद्यालयेन स्थापितमस्ति। ग्रामीण क्षेत्रे स्थितम् एतत् संस्थानम् चिकित्सा शिक्षा स्वास्थ्य सेवायाः च दृष्ट्या स्थापितमस्ति। अत्र चिकित्सा शिक्षा गुणवत्तापूर्णं च चिकित्सकीयं निरीक्षणं निःशुल्कं प्रदास्यते। प्रधानमंत्री तत्र बेंगलुरु मेट्रो रेलयानस्य नूतनपट्टिकायाः उद्घाटनं चापि करिष्यति। मध्याह्ने तावत् मेट्रो यात्रामपि करिष्यति। एषा मेट्रो पट्टिका यात्रिभ्यः स्वच्छ द्रुत सुरक्षितां च यात्रा सुविधां उपलम्भयिष्यति, येन जनसम्मर्दे तत्र स्थले जनानां कृते यातायातस्य सुविधा सरला स्यात्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्ष